नमस्कार, मी मनीषा. आज शारदीय नवरात्रोत्सव सुरू आहे. आजचा पहिला दिवस. माझ्या चॅनलतर्फे आपणा सर्वांना नवरात्रोत्सवानिमित्त खूप खूप शुभेच्छा. आज नवरात्रोत्सवाच्या निमित्तानं मी मला येईल तसं श्री सूक्तम आपल्यासमोर सादर करणार आहे. श्री सूक्तम. हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपौवह्ये श्रीर्मार्देवीर्जुषतां कासोस्मितां हिरण्यप्राकाराम् आर्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपौवह्ये श्रियं चन्द्रां प्रभासां यशसां ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवस्सख कीर्तिश्च मणिना सह प्रादुर्भूतोऽसुराष्ट्रमेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णुद मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपौवह्ये श्रियं मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कूले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लितवसमे गृहे निचदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म आवह आर्द्रां यष्करिणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो म आवह तां म आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यस्वान् विन्देयं पुरुषानहं यशुचिप्रयतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं 15 श्रीकामः सततं जपेत्. आता फलश्रुती. पद्मानने पद्म ऊरु पद्माक्षी पद्मसंभवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम् अन्नदायै गोदायै धनदायै महाधने धनं मे जुषतां देवी सर्वकामांश्च देहि मे पद्मानने पद्मिनी पद्मपत्रे पद्मप्रिये पद्मपद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले तत्पादपद्मं मयि सन्निधस्व पुत्रं पौत्रं धनं धान्यं हस्तश्वाश्वतरीरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमश्विना वैनतेयः सोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः
न क्रोधो न च मात्सर्यं न लोभो नाशुभा मतिः भवन्ति कृत्पुण्यानां भक्त्या श्रीसूक्तजापिनां सरसिजनिलये सरोजहस्ते धवलतराङ्कुशगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं श्रीवर्चस्वम् आयुष्यम् आरोग्यम् आविधाच्छोभमानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः महालक्ष्मै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् महालक्ष्मै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् महालक्ष्मै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्. धन्यवाद. मला येईल तसं मी श्रीसूक्त आपल्यासमोर सादर केलं. आपण माझ्या चॅनलला सबस्क्राईब करा, कॉमेंट्स द्या, चुकलं असेल तरी तशी कॉमेंट्स द्या, मी त्याच्यात सुधारणा करीन. आणि धन्यवाद. जय अंबा माता की जय. जय श्रीराम.